ओ नामा शिवाय नमस्कार आज सोमवारच्या रात्री झोपण्याआधी अवश्य ऐकून पहा दरिद्र पाप सर्वारिष्ट व विनाश करणारे शिवस्तोत्र नमस्तभ्यम्य भगवते शंकराय महात्मने जगदुत्पत्तीविनाशाणा हेतवे मोक्षयितवे हे सर्वदेवादिदेवाय पार्वतीपतये नमः ऋषियोगीमुनिन्दाणं त्वमेव परमागतिः ब्रह्माण्डगोलके देव दयालूनां त्वमग्रणी नत एव पीतं त्वया हालालं विषम् महादेव, चन्द्रालङ्कृतमस्तक परमेश्वर मां पाहि भयं वारय वारय सर्वपापं प्रशमय सर्वतापं निवारय दुःखं हर हराशेषं मृत्युं विद्रावय धृतं स्तुतिं कर्तु न मे शक्ति स्तवगत्य गोचर देहि सत्सङ्गतिं बकिन्त निश्चलं त्वयि शङ्कर सर्वरिष्टं परिहर सर्वशत्रून् विनाशय हर सर्वेश सर्वान् कामान् प्रपूरय मुखे नाम दृशोरूपम् हृदये त्वत्पदाम्बुजं मम स्तुते नमः साम्ब प्रसन्नो भव सर्वदा त्वदर्शनविधिं जाने न भक्तिस्त्वयि मे हुदि अथाप्यनुग्रहाणेश केवलं दययोद्धर